अभ्यावहति कल्याणं विविधं वाक् सुभाषिता सैव दुर्भाषिता राजननर्थायोपपद्यते। शिवं शुभं शं कल्याणं च प्रति सदा समभीप्सुकाः अयि दर्शनप्रियाः अस्मदीयाः दर्शकाः। सुभाषित दुर्भाषितयोः तात्विकार्थ ज्ञातारः अयि प्रियाः वार्तावली वीक्षकाः सादरं प्रणताः वयम् अभिनन्दामः सर्वान्। अहमस्मि नारायण दत्तः। अहं च अस्मि नीतीश भारद्वाजः। सम्यक्। दर्शकाः स्ववचो विन्यासात् पश्चात् तत्र भवतः तत्र भवतीः च वयं सत्कुर्मः। अथ इतः परं प्रस्तोतुं सिद्धाः वयम् आद्यं प्रभागं नाम अद्यतनं सुभाषितम्। एतत् कार्यममराः संश्रुतं मे धृतिः शम सत्यधर्मानुवृत्तिः ग्रन्थिं विनीय हृदयस्य सर्वं प्रिया प्रिये चात्समं नयित। मनुष्य का कर्तव्य है रचना करना, इंद्रियों और मन को वश में करना, सत्य एवं धर्म का पालन करना तथा सभी पूर्वाग्रहों को त्याग कर हर किसी के साथ समान व्यवहार करना, चाहे कोई उसे पसंद करे या न करे। Man's duty is to create, control the senses and mind, follow truth and religion, and give up all prejudices and treat everyone equally, whether anyone likes him or not. सम्यग् उपन्यस्तम् अभवत् सुभाषितम् एतत्। अस्माभिः सर्वान् आलक्ष्य समः व्यवहारः तु करणीयः एव। आम्, यथा साप्ताहिकवार्ताः आश्रित्य वयं सर्वविधं क्षेत्रं स्प्रष्टुं समत्वम् आचरामः। सत्यं। तर्हि आयान्तु दर्शकाः, जानीमः साप्ताहिकं घटनाजातं समत्वपुरस्सरं संक्षिप्तस्वरूपे। प्रधानमंत्री नरेंद्र मोदी चित्रकूट प्रवासावधौ श्री तुलसीपीठ परिसर स्थिते मन्दिरे पूजनं कृतवान्। तत्रैव संस्कृत महाविद्यालयस्य अवलोकनं कृत्वा जगद्गुरु रामभद्राचार्यमपि तुलसीपीठन्यासे मिलितवान्। तेन जगद्गुरु रामभद्राचार्येण लिखितानां त्रयाणां ग्रन्थानां विमोचनं विधाय संस्कृतभाषायाः माहात्म्यमपि प्रकटितम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः कर्नाटक तमिलनाडु राज्ययोः द्विदिवसीय यात्रां कृतवती। राष्ट्रपतिः कर्नाटकस्य बेंगलुरु नगरे भारतीय प्रबन्धन संस्थानस्य स्वर्ण जयन्ती समारोहस्य स्थापना सप्ताहम् उद्घाटितवती। केन्द्रीय गृहमन्त्री अमित शाह तेलंगाना राज्ये सरदार वल्लभभाई पटेल राष्ट्रीय आरक्षि सेवा अकादम्यां भारतीय आरक्षि सेवायां परिवीक्षाधीनानाम् अधिकारिणां 75क्रमिके दीक्षान्त संचलने मुख्यातिथित्वेन सम्मिलितः जातः। अमित शाहः विधानसभा निर्वाचनानि आलक्ष्य अपि प्रवासान् आरब्धवान्। गाजा क्षेत्रे मानव विषयाधारे संघर्ष विरामपरः प्रस्तावः संयुक्तराष्ट्रमहासभायां पारितं गतः। एतस्य प्रस्तावस्य पक्षे 20+ मतानि जातानि, तत्रैव विरोधे केवलं 14 मतानि अभवन्। अत्र भारत ब्रिटेन कैनेडा जर्मनी देशान् समेत्य 45 देशाः मतदाने भागं न गृहीतवन्तः। मेरी माटी मेरा देश इत्यस्य अभियानस्य अन्तर्गतं देशस्य विभिन्नेभ्यः राज्येभ्यः मृत्तिकानाम् अमृतकलशानां च आगमनं प्रवर्तमानम्। दक्षिणतः तिरुवनन्तपुरम् इत्यतः किं वा पूर्वोत्तरराज्येभ्यः अपि सोत्साहं दिल्लीम् आनीयमानाः मृत्तिकाभृताः अमृतकलशाः। राष्ट्रीय स्वयंसेवक संघस्य मुख्यालये नागपुरे जातं विजयादशम्यां भव्यम् आयोजनं। कार्यक्रमे राष्ट्रीय स्वयंसेवक संघ प्रमुखं डॉक्टर मोहन भागवतं समेत्य अनेके स्वयंसेवकाः गणमान्याः च उपस्थिताः आसन्। एतस्मिन् कार्यक्रमे प्रसिद्धः संगीतकारः गायकः च शङ्कर महादेव नित्येशः मुख्यातिथिरूपेण उपस्थितः जातः। चीनदेशे प्रवर्तमानासु एशियन पैरा गेम्स इति क्रीडासु भारतीय क्रीडकानां प्रवर्तमानं भद्रं प्रदर्शनं। श्रेष्ठ प्रदर्शनकर्त्रा भारतीय दलेन शताधिकानि पदकानि सन्ति जितानि। 37तम राष्ट्रीय क्रीडानां गोवा राज्ये शुभारम्भः जातः। नवम्बर मासस्य 9 दिनाङ्कं यावत् एताः राष्ट्रीय क्रीडाः भवन्ति आयोजिताः। साम्प्रतं महाराष्ट्र राज्यमेतासु क्रीडासु भजते शीर्षत्वम्। सप्रवाहं प्रस्तुतं गताः प्रवाहि वार्ताः अस्मदीयाः। वस्तुतः यत्र अन्तिमम् अथ आदिभूतं यत् किमपि तदेव बहुभिः बहुकालं यावत् संस्मर्यते। अवगतः मया भावत्कः आशयविशेषः। वीक्षकाः, अचिरादेव आरब्धः आदिमहोत्सवः तत्र अहमदाबादनगरे।
तत्र किमस्ति आदिमहोत्सवस्य स्वारस्यम् इति जानीमः तावत् एतया अस्मदीयवृत्तप्रस्तुत्या। आदिमहोत्सवः तथा विधः अनन्ताकाशः अस्ति यत्र भारतस्य विविधाः इन्द्रधनुषः विभिन्नवर्णानिव प्रस्तुताः भवन्ति। तथैव आदिमहोत्सवः आदिवासीनां जनजातीनां संस्कृतिं प्रदर्शयितुम् एकः प्रयासः अस्ति यत्र आदिवासीनां संस्कृतिः, शिल्पकलाः, व्यञ्जनानि, वाणिज्यं, पारम्परिककलाः प्रस्तूयन्ते। अयं महोत्सवः जनजातीय प्रकरण मन्त्रालयान्तर्गतस्य जनजातीय सहकारी विपणन विकास महासंघ समवायस्य च एकः पदक्षेपः अस्ति। आदिमहोत्सवस्य आयोजनं भारतस्य विभिन्न राज्येषु प्रतिवर्षं भवति, यस्य आरम्भः 2017 वर्षे अभवत्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अपि महोत्सवस्य विशेषता विषये महता प्रतिपादितम्। ये आदि महोत्सव विविधता में एकता, हमारे उस सामर्थ्य को नई ऊंचाई दे रहा है। ये विकास और विरासत के विचार को और अधिक जीवंत बना रहा है। मैं अपने आदिवासी भाई बहनों को और आदिवासी हितों के लिए काम करने वाली संस्थाओं को इस आयोजन के लिए बधाई देता हूं। साम्प्रतम् आदिमहोत्सवस्य आयोजनं गुजरातस्य अहमदाबाद नगरे वस्त्रपुर हाट मेलके भवति, यस्य उद्घाटनं केन्द्रीय जनजातीय प्रकरण मन्त्री अर्जुन मुण्डा इत्यसौ गुजरातस्य मुख्यमन्त्री भूपेन्द्र पटेलः च संयुक्तरूपेण कृतवन्तौ। अस्य 10 दिवसीय कार्यक्रमस्य विषयः अस्ति आदिवासीनाम् उद्यमिता, शिल्प, संस्कृति, वाणिज्यानाम् उत्सवः। अस्य आयोजनम् अक्टोबर् मासस्य 25 दिनाङ्कात् आरभ्य नवम्बर् मासस्य 3 दिनाङ्कं यावत् भवति। केन्द्रीय जनजातीय मन्त्री अर्जुन मुण्डाः उद्घाटनसत्रं सम्बोधयन् उक्तवान् यत् भारते विभिन्नादिवासी समूहैः संरक्षित पारम्परिक हस्तशिल्पकला प्रदर्शने आदिमहोत्सवः अतीव महत्वपूर्णः अस्ति। 10 दिन के जो राष्ट्रीय जनजातीय उत्सव है गुजरातवासी मनाएं। यहाँ के व्यंजन, यहाँ के शिल्प, यहाँ के कला, अन्य उत्पादों को इस भाव से देखें कि कितनी आत्मीयता के साथ भावनाएं उसमें जुड़ी हुई है और उस भावना में एक मिठास है, एक स्वाद है, एक स्पंदन है, एक आनंद है। उसका अनुभव करते हुए आप भी आनंद हो। महोत्सवे आभारतात् 200 आदिवासी कलाकाराः भागग्रहणं कुर्वन्ति। वस्तुतः अस्य महोत्सवस्य आयोजनेन देशे व्याप्तानां विभिन्नानाम् आदिवासी जनजातीनां कृतयः एकरूपे एकस्मिन् स्थले एव दृष्टिङ्गताः भवन्ति। वार्तावलिवृत्तं जीडी न्यूज़। शोभनम् आरम्भः भवतु आद्यः, प्रयासः वा भवतु आद्यः, सर्वदा एव आदिभूतं संस्मर्यते एव। सत्यं, संस्कृतस्य प्रचाराय प्रसाराय च आधुनिकप्रयत्नान् कश्चित् समीक्षेत तदा आद्यं नाम संस्कृतभारत्याः एव मनसि स्यात् समायातम्। अवश्यं, तस्यामेव संस्थायां महामन्त्री दायित्वनिर्वाहकः राजते श्रीमान् सत्यनारायणभट्टः। तेन एव सत्यनारायणभट्टवर्येण सह संस्कृतसंवादं साधितवान् अस्मदीयसहयोगी गवीशः द्विवेदी। तावत् तमेव पश्यामः संवादविशेषम्। नमः वार्तावली दर्शकेभ्यः। दूरदर्शन समाचारस्य वार्तावली कार्यक्रमे अद्य अस्माभिः सह संवादातिथिः अस्ति तादृशः जनः यः संस्कृताय स्वीयं जीवनं समर्पितवान्। संस्कृतभारती संघटने 32 वर्षेभ्यः पूर्णकालिकः एषः कार्यकर्ता अस्ति सत्यनारायणभट्ट महोदयः। महोदय, एतस्मिन् संवादक्रमे भवते हार्दिकं स्वागतं करोमि। नमो नमः। नमस्ते। सर्वेभ्यः नमस्कारः। सर्वप्रथमं वयं ज्ञातुम् इच्छामः यत् संस्कृतभारती संघटनं मन्ये संस्कृतक्षेत्रे बृहत्तमं किञ्चन संघटनमस्ति।
वस्तुतः कीदृशः अस्ति एतस्य सङ्घटनस्य तत्र इतिहासः? भारतस्य स्वातन्त्र्यस्य अनन्तरं भारते संस्कृतकार्यस्य वेगः विशेषतया वर्धितः। तत्र 1980तमे वर्षे संस्कृत आन्दोलनं भारते आरब्धं, भाषा आन्दोलनं। कर्नाटके आरब्धम् आन्दोलनम् अद्य सम्पूर्णदेशव्याप्तमस्ति। विदेशेषु अपि संस्कृतकार्यं चलति। कार्यकर्तारः संस्कृतसम्भाषणं पाठयन्ति। संस्कृतं सरलं, संस्कृतम् अस्माकं सर्वेषां, संस्कृतम् अद्य आधुनिकभारतेपि अपेक्षितम् अस्ति इति जनाः अपि चिन्तयन्ति। अतः सरलसंस्कृतसम्भाषणमाध्यमेन वयं संस्कृतस्य कार्यस्य आरम्भं कृतवन्तः स्मः। अद्यपर्यन्तं देशस्य सर्वेषु अपि राज्येषु, सर्वेषु अपि जनपदेषु संस्कृतसम्भाषणशिबिराणि संस्कृतभारत्या चालितानि। तत्र समाजस्य सर्वविधाः जाति मत प्रान्त भेदेन विना सर्वेभ्यः संस्कृतभारती संस्कृतं पाठयति इति कारणतः संस्कृतं सरलम् अपि अस्ति, संस्कृतं सर्वेषाम् अपि अस्ति। विशेषतया संस्कृतं समाजे आगच्छेत् केवलं विद्यालयेन महाविद्यालये केवलं न, संस्कृतक्षेत्रे केवलं न, संस्कृतं सर्वेषाम् अस्ति इति कारणतः संस्कृतभारती विभिन्न शैक्षणिकसंस्थासु, सांस्कृतिकसंस्थासु, धार्मिकसंस्थासु, राजनैतिकक्षेत्रे अपि विद्यमानाः अपि संस्कृतं पठेयुः। तदर्थमपि वयं शिबिराणि चालितवन्तः। पूर्वं पार्लिमेण्ट् मध्ये सम्भाषणशिबिरं जातं, कुत्रचित् विधानसभा सदस्येभ्यः वयं सम्भाषणशिबिराणि चालितवन्तः। एवं IAS अधिकारिभ्यः संस्कृतशिबिराणि चालितानि। IIT मध्ये साफ्ट्वेर् तन्त्रज्ञाः ये सन्ति तेभ्यः अपि संस्कृतसम्भाषणशिबिराणि चालितानि सम्पूर्णभारते। अद्य भारतस्य कन्याकुमारीतः हिमालयपर्यन्तं, कश्मीरपर्यन्तं, गुजरात्तः अस्सां पर्यन्तम् अपि संस्कृतकार्यकर्तारः संस्कृतसम्भाषणं पाठयन्ति। संस्कृतभारत्याः उद्देशः एव समाजे संस्कृतविषये रुच्युत्पादनं। जनाः रुचिं यदि प्राप्नुवन्ति स्वाभाविकतया तस्य स्वादं प्राप्तुम् अग्रे अग्रे गच्छन्ति। अस्माकं 42 वर्षाणाम् अनुभवस्य आधारेण अहम् एवं वक्तुं शक्नोमि, संस्कृतम् अद्य सर्वेषामपि भाषा अस्ति। सम्भाषणतः आरभ्य शास्त्रपर्यन्तं संस्कृतस्य पाठनम् अस्माकम् उद्देशः। सत्यं, यथा भवान् उक्तवान् गुरुकुलेषु तु संस्कृतं पाठ्यते एव, परमहं श्रुतवान् यत् संस्कृतभारती विशेषरूपेण सर्वेभ्यः, अभियन्तारः भवन्तु अथवा चिकित्सकाः, सर्वेभ्यः अपि संस्कृतं पाठयति। कीदृशं वस्तुतः अस्ति संस्कृतभारत्याः कार्यरूपं? के प्रकल्पाः सन्ति? शैक्षणिक आयामेषु सम्भाषणशिबिरं, सरलसंस्कृतपरीक्षा, पत्राचारयोजना, बालसंस्कारकेन्द्रं, ततः आरभ्य ते उत्तरोत्तरं संस्कृतस्य काव्यशिक्षणं, व्याकरणशिक्षणम् इत्यादि अपि पठन्ति। ये पठितुम् इच्छन्ति तादृशानां कृते पठनसाहित्यं संस्कृतभारत्या निर्मितानि सन्ति। अद्यपर्यन्तं भाषा, व्याकरणम्, अन्यत्र उपन्यासपुस्तकानि, कथासाहित्यानि, एवं 350 अधिकपुस्तकानि संस्कृतभारत्या निर्मितानि। यानि पुस्तकानि सर्वेभ्यः समाजबान्धवेभ्यः उपयुक्तानि भवेयुः संस्कृताध्ययने इति एकः क्रमः। एतत् सर्वं के कुर्वन्ति इत्युक्ते कार्यकर्तारः। अतः तेभ्यः वयम् आवासीयप्रशिक्षणं कुर्मः। त्रिविधं प्रशिक्षणम् अस्माकं: भाषाबोधनवर्गः, भाषाप्रबोधनवर्गः, शिक्षकप्रशिक्षणवर्गः। 7 दिनानां, 12 दिनानां, 15 दिनानाम् एवं प्रकारेण संस्कृतं पाठयितुम् इच्छुकानां सामाजिकानां कृते वयम् एतादृशं प्रशिक्षणवर्गद्वारा प्रशिक्षणं दद्मः। ततः ते स्वस्वस्थाने स्थित्वा संस्कृतस्य पठनपाठनं कुर्वन्ति। श्रवणं, भाषणं, पठनं, लेखनम् एवं चतुर्विधकौशलानामपि पाठनं संस्कृतभारत्याः कार्यकर्तारः कुर्वन्ति। अग्रे तावत् प्रष्टुम् इच्छामि, देशे अर्थात् भारते संस्कृतकार्यं तु प्रवर्तते एव, परं श्रुतमस्ति, अस्माभिः दृष्टं च अस्ति यत् भारतात् बहिः अपि संस्कृतकार्यं महता वेगेन
प्रचलत् अस्ति तद्विषये बोधयतु। अमेरिकादेशस्य 50 अधिकनगरेषु केनडा मध्ये, आस्ट्रेलिया, न्यूजीलैंड, इंग्लैंड, आयरलैंड, पुनः सऊदी अरेबिया, कुवैत, मस्कत, सिंगापुर एवं प्रकारेण विश्वस्य विभिन्नदेशेषु संस्कृतकार्यं चलति। अस्माकं तु मुख्य उद्देशः अस्ति यत्र विश्वे भारतीयाः निवसन्ति भारतीयान् वयं संस्कृतम् आदौ पाठयेम। यदि कश्चन वैदेशिकः पठितुम् इच्छति तस्मै अपि वयं पाठयितुं व्यवस्थां कल्पितवन्तः एव स्मः। विशेषतया अस्माकं कार्यस्य परिणामतः अमेरिकायां यत्र अष्टमकक्षातः द्वादशीकक्षापर्यन्तं छात्राः पठन्ति तेभ्यः अमेरिका सर्वकारेण एका व्यवस्था कल्पिता अस्ति। संस्कृत एस् ए फॉरेन लैंग्वेज इति माध्यमेन सैफल इति एक कोर्स चलति यत्र छात्राः संस्कृतसम्भाषणस्य पाठनस्य लेखनस्य अभ्यासं कुर्वन्ति। यथा भारते विद्यालयेषु षष्ठकक्षातः संस्कृतमस्ति तथा अमेरिकायामपि वैदेशिकभाषारूपेण संस्कृतं पठयितुम् एकम् अवसरं कल्पितवन्तः इति विशेषः। अद्यपर्यन्तं तन्माध्यमेन 2000 छात्राः अमेरिकायां संस्कृतं पठन्ति। तेषां द्विस्तरीयप्रशिक्षणम् अमेरिकायां भवति। तृतीयस्तरस्य 15 दिनानाम् आवासीयप्रशिक्षणं भारते भवति। तत्र आगत्य यदा पठन्ति तदनन्तरं तेभ्यः अमेरिका संस्कृतभारत्या प्रमाणपत्रं दीयते। तत् मानितमस्ति अमेरिका सर्वकारेण। सो तेन छात्राः अपि संस्कृतम् अमेरिकादेशे पाठयितुमपि शक्नुवन्ति। सो तथा अस्माभिः व्यवस्था कल्पिता अस्ति। इतोपि एकम् आनन्दानुभवं स्मरामि संस्कृतभारत्याः, यतः ऐषमः संस्कृतदिवसावसरे माननीयः प्रधानमन्त्री मन की बात इत्यस्मिन् कार्यक्रमे संस्कृतभारत्याः विशेषम् उल्लेखं कृतवान् आसीत्। ततः किमपि भवदीयः नाम किमपि कथनं? भारतस्य प्रधानमन्त्री नरेंद्र मोदी महोदयस्य मन की बात कार्यक्रमस्य अनन्तरं देशे मम प्रवाससमये अहं पश्यामि जनाः अपि पृच्छन्ति वदन्ति सो प्रधानमन्त्री महोदयः अपि संस्कृतं पठतु इति उक्तवान्। अतः संस्कृतम् अवश्यम् अद्य पठनीयम् इति। विशेषतया एकं वाक्यं वा प्रतिदिनं जनाः पठेयुः, सुभाषितानि जानीयुः छात्राः मातरः। सो तदर्थं भवन्तः सुभाषितानि पाठयन्तु इति प्रधानमन्त्री महोदयस्यापि अपेक्षा अस्ति, अभिप्रायः अस्ति। अतः समाजे तु संस्कृतविषये इदानीं जागृतिः विशेषरूपेण उत्पन्ना अस्ति। अतः अहं दूरदर्शन जनान् अपि अभिनन्दे, प्रधानमन्त्रिणः अपि अभिनन्दनं करोमि अस्मिन् सन्दर्भे महोदय। अधुना एतत् IKS भारतीयज्ञानपरम्परा इति नाम्ना कश्चन प्रमुखः विभागः अस्ति। तदन्तर्गतं संस्कृतकार्यं कीदृशं जायमानम् अस्ति? भवान् अपि तत्र नाम मार्गदर्शनं करोति। एवं भारतीयज्ञानपरम्परा संस्कृतम् एव भारतस्य ज्ञानभाषा अस्ति। यथा जनभाषा व्यवहारभाषा अस्ति तद्वत् एव भारतस्य निधिः संस्कृते अस्ति। तस्य संरक्षणं करणीयम्, अपि च सर्वसमाजबान्धवेभ्यः तत् ज्ञानम् उपलब्धं स्यात्। तदर्थं ज्ञाननिधेः रक्षणार्थं विद्यमान एक पोर्टल् अस्ति विकिपीडिया इति। भारतीयभाषासु अपि विकिपीडिया अस्ति, संस्कृते अपि आसीत्, परन्तु संस्कृतभारत्या कण्टेण्ट् निर्माणं essay.wikipedia मध्ये आरब्धम्। अद्य वेदानाम् उपनिषदानां सर्वशास्त्राणाम् अत्यन्तम् आधुनिकविषयाणां क्रिकेट् जनानां सिनेमा जनानां विषयेपि विकिपीडिया मध्ये संस्कृतविषये वयं लिखितवन्तः। तस्य परिणामतः तस्य उपयोगकर्तारः अपि छात्राः बहवः अस्माभिः दृष्टाः। इदानीं गत 3 वर्षेभ्यः पूर्वं संस्कृतभारत्या विशेषतया डिजिटल लाइब्ररी प्रोजेक्ट इत्यपि स्वीकृतं। यतः ग्रन्थालयः भवेत्, तेन भारतस्य सर्वं ज्ञानमपि तत्र सङ्गृहीतं भवेत्, तदपि विश्वे विद्यमानेभ्यः सर्वेभ्यः अपि उपलब्धं स्यात् इति कारणतः वयं भारती सम्पत् .in इति वेब्सैट् उपयुज्य कार्यस्य आरम्भं कृतवन्तः। तत्र मूलग्रन्थाः भवन्ति, PDF ग्रन्थाः। तेन सह वयं OCR उपयुज्य तद् कन्वर्ट् कुर्मः। तदनन्तरं यूनिकोड मध्ये कन्वर्ट् करणानन्तरं प्रत्येकम् अपि ग्रन्थस्य परिष्कारः क्रियते। एतावत् पर्यन्तं 4000 ग्रन्थाः परिष्कृताः तत् पोर्टल् मध्ये उपलब्धमस्ति। अग्रे अस्माकं योजना अस्ति IKS योजना अन्तर्गतरूपेण तत्र MHRD सहयोगः अपि अस्ति, AICT सहयोगः अपि अस्ति इति अत्र
अहम् उल्लेखं कर्तुम् इच्छामि। विश्वविद्यालयानामपि सहयोगः अस्ति। एतस्मै संस्कृतमयसंवादाय भवान् समयं कल्पितवान्, तदर्थं दूरदर्शनसमाचारपक्षतः वार्तावलीगणपक्षतः च भवते हार्दिकान् धन्यवादान् ज्ञापयामि। नमो नमः। रुचिकरः संस्कृतसंवर्धकः संवादः एषः। अधुना रुचिकरं संस्कृतसंवर्धकमेव सङ्गीतनिर्झरी प्रकल्पं प्रसारयितुं सज्जः वयम्। अद्य एतदर्थं संस्कृतसंवर्धनप्रतिष्ठानेन निर्मितं प्रस्तुतं च एतं दृश्याङ्कितं गीतविशेषं शृणुमः। दुर्वहमत्र जीवितं जातं प्रकृतिरेव शरणम् शुचिपर्यावरणम् शुचिपर्यावरणम् दुर्वहमत्र जीवितं जातं प्रकृतिरेव शरणम् शुचिपर्यावरणम् शुचिपर्यावरणम् साधु रुचिकर रीत्या पर्यावरण शुचिता सूचिता गीतमाध्यमेन। परमधुना तु सूच्यमानाः वयं घटिकया यत् वार्तावल्यः अद्यतनः अङ्कः एषः समापनीयः इति। आम्, घटिकया तु अर्धहोरावध्यर्थमेव अनुमताः वयम्। भवतु बद्धपरिकराः भवामः अग्रिमाङ्कप्रस्तुत्यर्थमेव। एवं तर्हि दर्शकाः अनुज्ञापनीयाः वयम् अभिनवाङ्कानयनाय। तावत् संस्कृतप्रियः सर्वः सेवतां संस्कृतं। समोदम् उल्लासयन्तु च एकैकमपि मानसम्। नमो नमः। शुचिपर्यावरणम् शुचिपर्या